यस्मिन्नेतद्विभातं यत इदमभवद्येन चेदं ययेतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। जन्माथो कर्मणाम स्फुटमिह गुणदोषादिकं वा न यस्मिन् लोकानामूर्तये यस्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तेररूपोऽपि च बहुतररूपोऽवभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नो तिर्यं चन्नमर्त्यं न च सुरमसुरं न स्त्रियं नोपुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टं यत्स्यान्निषेधे सति निगमसतैर्लक्षणावृत्य तस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। मायायां बिम्बितत्वं सृजसि महदहङ्कारतन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैरपि सकलजगत्स्वप्नसङ्कल्पकल्पं भूयस्थं सर्वं कमठैव पदान्यात्मनाकालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्द ब्रह्मेति कर्येत्यनुरिति भगवन् काल इत्यालपन्ते स्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानं वेदान्तैर्यत्युगेतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिकृतकृष्ण तस्मै नमस्ते। सत्त्वेनासक्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते या सावविद्या गुणफणिमतिवद्विश्वदृश्यावभातम् विद्यात्वं सैव याता श्रुतिवचनलवैरत्कृपास्यञ्जलाभे संसारारण्यसद्यस्रुटनपरशुतामेति तस्मै नमस्ते। भूषासु स्वर्णवद्वा जगति घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाप्यद्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीता पद्मजाद्या पुनरुचितबलेनाहरन्त्येऽनुकालं येनैवारोपिता प्राङ्निजपरमपि तेच्छावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम्। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरश्चैकवाक्यं त्रीशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपं तिस्रोऽवस्थाविदन्तं त्रियुगजनिषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिविरहमनिशं योगभैर्भजे त्वाम्।
సత్యం శుద్ధం విబుద్ధం జయతి తవ వపుర్నిత్యముక్తం నిరేహం నిర్ద్వంద్వం నిర్వికారం నిఖిల గుణగణ వ్యంజనాధారభూతం నిర్మూలం నిర్మలం తన్నిరవధి మహిమోల్లాసి నిర్లేలవంతః నిస్సంగానాం మునీనాం నిరుపమ పరమానంద సాంద్ర ప్రకాశం. దుర్వారం ద్వాదశారం త్రిశత పరిమిళషష్టి పర్వాభివేతం సంభ్రామ్యత్క్రూరవేగం క్షణమనుజగదాచ్ఛిద్య సంధావమానం చక్రం తే కాలరూపం వ్యసయతు నతు మాం త్వత్పదైకావలంబం విష్ణో కారుణ్య సింధో పవనపురపతే పాహి సర్వామయౌఘాత్.